धाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन् आत्मनि मायया बहिर्बोधभूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। क्रमनियमः वादिना क्रमनियमः न स्वीकृतम्। क्रमनियम पक्षे क्रमनियमे या श्रुतयः उदाह्रियन्ते क्रमनियमे क्रमनियमस्य उपोद्बलकत्वेन या काचन श्रुतयः उदाह्रियन्ते तापि अनेन न स्वीकृतम्। तत्र हेतुः अस्य असन्तोषहेतुः अद्य विचार्यते। अच्छा, ये श्रोतव्य इति वाक्येन वेदान्तश्रवणं साक्षात् विधीयत इति चेत् न। विधिः विधित्व प्रयोजक रूप संपत्त्यभावात्। विधित्व प्रयोग रूप संपत्तिः किम्? अपूर्व विधिः नित्यविधिः परिसंख्यान विधिः नियोग विधिः। तो न च परिसंख्यान विधिः। और एक बारम ये पठ्यते केवी कृष्णन महाभाग मूलम पठ्यताम्। क्रमनियमो न युक्तः यद्यप्यक्षरग्रहण मात्र पर्यवसायित्वम् अध्ययन विधेः तथापि विचारयोर् न प्रवृत्य संभवः। सांगाध्ययनेन आपाततः पदार्थमात्र प्रतीतेः। अत्र क्रमनियमः अध्ययनम् अक्षरग्रहणं तदनन्तरं पदार्थप्रतीतिः अर्थज्ञानं तदनन्तरं विचारः। तदनु ब्रह्मस्थूलोपासनज्योतिष्टोमादि विधायकानां वाक्यानां सूक्ष्मोपासनभूत दहरादि विद्या विधायकानां च परस्पर विरोधाभासं पश्यन् तद्विचारे पुरुषार्थाकांक्षी पठ्यतां पुरुषार्थाकांक्षी पुरुष स्वयमेव प्रवर्तते ततो नानिबन्धनो विचारः अनिबन्धनः न भवति किन्तु निबन्धन एव। परस्पर विरोधाभासं पश्यन् तद्विचारे पुरुषार्थाकांक्षी स्वयमेव प्रवर्तते। अच्छा, तत्र अनेक पुरुषार्थ द्वारा अनेक पदार्थ कर्तृत्वस्य युगपद दर्शनात् पूर्वतन्त्रेपि सान्तपनीयात् उत्कर्षेद अग्निहोत्रं सवनद्वैगुण्यात् इत्यधिकरणे श्रवणादिकालेषु अपि अवश्यानुष्ठेयानां कर्मणाम् अनुष्ठानसिद्धये धर्मविचार प्राथम्य अर्थात आपतति इति विचारयोः क्रमनियमसिद्ध्युपयोगित्वात् विद्यानुष्ठान कालानुष्ठेय कर्म समुच्चये प्रामाण्य दर्शनम्। अत्र विद्यांच यस्तद्वेदो भयगुंसः विद्यया मृत्युम् अविद्यया मृत्युं तीर्त्वा विद्यया मृतमश्नुते। अत्र विद्यायाः अविद्यायाः इति विद्या अविद्या च पदयोः अर्थः शवार्कमणि दीपिकाकारेण अपि और श्रीकण्ठाचार्येण अपि भिन्नं कृतं। यथा अस्माकम् आचार्यैः स्वीकृतं विद्यानाम कर्म विद्यानाम उपासना अविद्यानाम कर्म तादृशो अर्थः न स्वीकृतम्। ननु न तेन विचारयोः कर्तृक्यसिद्धिरस्ति ततः प्रयोगैक्यसिद्धिरिति चेत् मा भूत्।
अत्र प्रमाणदर्शनं विद्यानुष्ठान काल अनुष्ठेय कर्म समुच्चये प्रमाणदर्शनं तत्र प्रमाणं वर्तते विद्यांच विद्यांच यस्तद्वेदो भयं सः तत्र वेद इति पदेन क्वचित् अनुष्ठानम् अपि कैश्चित् गृह्यते एवं जानाति वेद उपासते वेद इति पदस्य उपनिषत्सु उपासते इत्यप्यर्थः क्रियते अच्छा सः तेनैव तेन तेन इति ब्रह्म पुण्यकृत् च सत्येन लभ्य तेन ऐति ब्रह्मविद् पुण्यकृत् च अस्य विचार पदसंगतिः क्रियते तेन ब्रह्मविद् पुण्यकृत् च ब्रह्मविद् वेतृत्वमपि कर्तृत्वमपि अर्थात् ज्ञान कर्म इत्यनयोः समुच्चयः तेन येति ब्रह्मविद् पुण्यकृत् च अपरः सत्येन लभ्यस्तपसा येष आत्मा सत्यं नाम ज्ञानं तपः नाम कर्म उपासना वा सम्यक् ज्ञानेन ब्रह्मचर्येण नित्यम् इत्यादिक ज्ञानकर्म समुच्चय वादिनी श्रुतिभिः श्रुतिरुपलभ्यते तत्र कथ्यते यत् ननु न तेन विचारयोः कर्तृक्यसिद्धिरस्ति ततः प्रयोगैक्य असिद्धिः कर्तृक्य सिद्धिरभावे प्रयोगैक्यसिद्धिः प्रयोग ऐक्य सिद्ध्यभावः इति चेत् महाभूत विनापि कर्तृक्यं क्रमनियमसिद्धौ किं तेन क्रमनियमसिद्धौ कर्तृक्यं विनापि क्रमनियमः सिद्ध्यति किं तेन ननु कर्तृक्यसिद्धा तेन नाम प्रयोगैक्यसिद्धिना किं कर्तृक्यसिद्धौ सिद्धौ एव एकेन कर्त्रा अनेककर्मणां युगपदनुष्ठातुम् अशक्यत्वेन क्रमाकांक्षायां क्रमविशेषनियामकानि प्रवर्तन्ते नायं नियमः अच्छा ये वादिना ननु अत्र ये असौ प्रत्यवस्थिताः कर्तृक्यसिद्धौ एकेन कर्त्रा अनेककर्मणां युगपदनुष्ठातुम् अशक्यत्वेन एकेन अशक्यत्वेन तर्हि एव अत्र क्रमनियमः वर्तते क्रमाकांक्षायां क्रमविशेषनियामकानि प्रवर्तन्ते नायं नियमः प्रयोगभेदेन कर्तृकारभेदेपि कर्तृत्वाधिष्ठानपुरुषैक्ये सति एकस्मिन् पुरुषे भिन्नप्रयोगतयापि युगपद उपनिपात्यतयोः कर्मणोः कर्मापेक्षा भवत्येव कर्तृत्व कस्मिन् पृष्ठे एतत् कस्मिन् पृष्ठे 49 पृष्ठसंख्या कियती अस्ति जी प्रथमसूत्रस्य प्रथमपादस्य प्रथम अस्य श्रीकण्ठभाष्ये जी भवतां 49 ग्रन्थः प्राप्तं पीडीएफ अस्ति पीडीएफ पञ्चचत्वारि पृष्ठे 45 पृष्ठे अच्छा जी अहम् अवलोकयामि 45 पृष्ठे अन्ते तत्र प्रयोगभेदेन कर्तृत्वाकारभेदेपि कर्तृत्वाधिष्ठानपुरुषैक्ये सति एकस्मिन् पुरुषे भिन्नप्रयोगतयापि युगपद उपनिपतितयोः कर्मणोः क्रमापेक्षा भवत्येव यहापि कर्तुम् ईप्सिततमं कर्म इति वैयाकरणरीत्या कर्मद्वयोर्युगपत् अनुपतितयोः कर्मणोः क्रमापेक्षा भवत्येव लौकिकेपि भवति वैदिके तु का कथा तत्र भिक्षामठगाञ्जानय तत्र गवामानयः तदनन्तरं भिक्षां मठति उभयः युगपत्येव युगपतनिपतितयोः कर्मणोः क्रमापेक्षा भवत्येव कर्तृत्वाकारकैक्यै ऐक्येभिः क्रमाकांक्षायां तदधिष्ठानपुरुषैक्यम् एव प्रयोजकम् कर्तृत्वकारकैक्येऽपि क्रमाकांक्षायां तत्रापि कर्तृकारकयोः ऐक्ये सति अपि क्रमापेक्षा भवत्येव तदधिष्ठान पुरुषैक्यम् एव तत्र अधिष्ठानं पुरुषैक्यम् एव प्रयोजकम्
तत्र पुरुषैक्यमेव अधिष्ठानपुरुषैक्यमेव तत्र प्रयोजकम्। साङ्गप्रधानकर्तुर्यजमानस्य एकत्वेपि याजमानातिरिक्तेषु पदार्थेषु साक्षात् कर्तॄणां अध्वर्यादीनां सत्वेन तत्र अनेक पुरुषद्वारक अनेक पदार्थ कर्तृत्वस्य युगपत् दर्शनात् अत्र कथ्यते तत्र अनेक पुरुष द्वारा अनेक पदार्थ कर्तृत्व युगपत् दर्शनात् पूर्वतन्त्रेपि सान्तपनीयात् उत्कर्षेद अग्निहोत्रं सवनद्वैगुण्याद् इत्यादिकरणे चातुर्मास्येषु साकमेधे पर्वणि मरुद्धः सान्तपनीभ्यो मध्यन्दिने चरुम् इति विहितायाः सान्तपनीयाः दैवमानुष्य प्रतिबन्धवशेन सायंकालेपि अनुवृत्तौ युगपद उपनिपतितयोः अग्निहोत्र सान्तपनीया अशेषयोः प्रयोगभेदेन भिन्नकर्तृकयोरपि क्रमश्चिन्तितः। अत्र क्वचित् अतिव्याप्तिशङ्का अनेन प्रदर्शितं। तत्र भिन्नकर्तृयोरपि सान्तपन अग्निहोत्र अशेषयोः प्रयोगभेदेन भिन्नकर्तृकयोरपि क्रमश्चिन्तितः। ननु एवं मुक्तरीत्या सहानुष्ठेयत्वेन ज्ञानकर्मसमुच्चये श्रुत्युपन्यासस्य विचारयोर अर्थात् क्रमनियमसिद्धौ उपयोगित्वेन कृतापेक्ष समाधानार्थतया संगतत्वेपि तयोरंगांगित्वात् अन्यतम रूपवत्वे श्रुत्यादि सदभाव प्रतिज्ञा न संगच्छति। तत्र श्रुत्यादि संभाव प्रतिज्ञा न संगच्छति। कथं? तयोर अंगांगित्वाद अन्यतम रूपवत्वे। यद्यपि कृतापेक्ष समाधानार्थतया सुसंगतम कृतापेक्ष समाधानार्थ विचारयोः अर्थात क्रमनियम सिद्धौ उपयोगित्वेन येषां श्रुतीनां यत् विद्यांच और तेन इति ब्रह्मविद् पुण्यकृत्य सत्येन अभ्यस्तपसा अपरः सम्यक् ज्ञानेन ब्रह्मचर्येण नित्यम् इत्यादि श्रुतीनाम् अत्र संगतिः नास्ति इति आशंक्यते। स्यादयं दोषो यदि श्रुत्यादि प्रमाणम् इत्यादि वाक्यं तत्र श्रुतिलिंगादि प्रमाण प्रतिज्ञापरं स्यात् न तु एवं। ये दोषः श्रुत्यादि सद्भाव प्रतिज्ञायाः कथम् अन्यतम रूपसत्त्वे अंगांगित्वात् अन्यतम रूपसत्त्वे सति तत्र श्रुत्यादि सद्भाव प्रतिज्ञा न संगच्छत। कस्मिन् विषये? क्रमपक्षे क्रमनियमपक्षे। स्यादयं दोषः यदि श्रुत्यादि प्रमाणम् इत्यादि वाक्यं तत्र श्रुतिलिंगादि प्रमाण प्रतिज्ञापरं स्यात्। श्रुति प्रमाणम् इत्यादि वाक्यं यदि श्रुति प्रमाणं न संभवति तदा खलु तथात्वं स्यात्। यतो हि श्रुति प्रमाणं संगच्छति। अच्छा, तो अत्र कथ्यते श्रुति प्रमाणं श्रुतिलिंगादि प्रमाण प्रतिज्ञापरं यदि न स्यात् न तु एवं। अर्थात् श्रुति प्रमाणम् इत्यादि वाक्यं श्रुतिलिंगादि प्रमाण प्रतिज्ञापरं नास्ति। किन्तु श्रुत्यादि प्रमाणम् इति वाक्यं तत्र श्रुतिलिंगादि प्रमाण प्रतिज्ञापरं न तु एवं नास्ति। किन्तु विचारयोः क्रमनियमे श्रुत्यर्थादि प्रमाण प्रतिज्ञापरम्। यत्र ये भेदः सम्यक् ऊहनीयम्। यदि श्रुत्यादि प्रमाणम् इत्यादि वाक्यं श्रुतिलिंगादि प्रमाण प्रतिज्ञापरं स्यात् तन्नास्ति। विचारयोः क्रमनियमे श्रुति अर्थादि प्रमाण प्रतिज्ञापरम्। लिंग प्रमाण परम नास्ति, श्रुति अर्थादि प्रमाण प्रतिज्ञापरं ये वाक्यं श्रुति वाक्यं वर्तते। श्रुत्यर्थम् अत्र प्रमाणं न तु श्रुतिलिंगम्। तस्यैव अत्र साक्षात् उपपादनीयत्वात् तस्य श्रुत्यर्थस्य
श्रुति अर्थस्य एव अत्र साक्षात् उपपादनीयत्वात् तद् विषयतया एव अग्रिमग्रन्थप्रवृत्तेश्चेति सर्वं समञ्जसम्। सिद्धान्तिना स्वपक्षः साधितम्। किन्तु पुनः वादी अत्र प्रत्यवस्थितः स्यादेतत् विचारयोः कर्तव्ये सति क्रमनियमचिन्तावकाशं लभते। विचारयोः तत्र क्रमनियमचिन्तावकाशं लभते, तत्रैव प्रमाणं न पश्यामः। श्रुतिप्रमाणं स्वीकृतं भवता साधितं यत् श्रुतिः श्रुत्यर्थ प्रमाणप्रतिज्ञापरः अयं क्रमनियमः विचारः, विचारयोः न तु श्रुतिलिङ्गादिप्रमाणपरं तु तत्सर्वं समञ्जसं। किन्तु विचारयोः कर्तव्यत्वे सति क्रमनियमचिन्तावकाशं लभते, तत्रैव प्रमाणं न पश्यामः। क्रमनियमचिन्ताविषये प्रमाणं न पश्यामः वेदादिषु। अर्थज्ञानफलकोऽध्ययनविधिः तत्र स्वाध्यायोऽध्येतव्यः इत्येव श्रुतिवाक्यं वर्तते। ज्ञानफलकोऽध्ययनविधिः विचारमन्तरेण स्वफलनिष्पत्त्यसम्भवात् काण्डद्वयस्यापि विचारम् आक्षिपति इति चेत् स्यादेतदेवं यदि अध्ययनविधिरर्थज्ञानफलकः स्यात्। स्पष्टं भवति न वा? स्पष्टं भवति। न तु अक्षरावाप्तिफलकः अध्ययनविधिः अर्थज्ञानफलकः स्यात्। अत्र अध्ययनविधिः द्वेधा वर्तते। अध्ययनविधि एकस्तु अक्षरग्रहणमात्रं भवति उच्चारण प्रत्युच्चारणरीत्या अनादि, यथा श्रीवैष्णवानां मते श्रीवैष्णवेषु श्रोत्रियः एवं परिभाष्यते येन अनादि अविच्छिन्न उपनयन परंपरातः उक्ति प्रत्युक्ति तारतम्य अक्षरग्रहणं कृतं, श्रुतेः अक्षरग्रहणं कृतं ते भवन्ति। तत्रैव प्रमाणं न पश्यामः। अर्थज्ञानफलको अध्ययनविधिः। अत्र अर्थज्ञानफलकाध्ययनविधिः अर्थज्ञानफलकोऽध्ययनविधिः विचारमन्तरेण स्वफलनिष्पत्त्यसम्भवात् काण्डद्वयस्यापि विचारम् आक्षिपति चेत् स्यात् यदि अध्ययनविधिः अर्थज्ञानफलकः स्यात्। अत्र अध्ययनविधिः ज्ञानफलकः न भवति। तो मूर्खस्थल शुकस्थल पठितम् अपि अध्ययनम् इति मन्यते। स तु अक्षरावाप्तिफलकः। अध्ययनविधिः इत्यत्र केवलम् अक्षरग्रहणम् एव अध्ययनम् इति भवति। तत्र अर्थज्ञानफलकत्वं पश्चात् अंगादि अध्ययनेन भवति। अक्षरावाप्तिफलकः स्वाध्यायोऽध्येतव्य इति तव्यप्रत्ययेन स्वाध्यायस्य अध्ययनप्राप्यत्वप्रतीतेः ननु। अच्छा, एतावता वादिनां पूर्वपक्षः कथयति स्वाध्यायोऽध्येतव्यः अत्र अध्ययनविधिः केवलम् अक्षरग्रहणं भवति, अर्थज्ञानं न भवति, फलकं न भवति। एतत्र वैयाकरणेषु अपि कश्चित् प्रथा वर्तते यत् केवलं श्रुतिमात्रं अधीयानः अक्षरग्रहणमात्रे पर्यवसिताः वैयाकरणगुरुणा अतीव कृपया अर्थज्ञाने व्याकरणाध्यापनेन अर्थज्ञाने नियोज्यते। तो अनेन एवं सूच्यते कि यत् वेदस्य अध्ययनफलं तत्र अक्षराव्याप्तिफलम् एव तत्र अक्षरावाप्तिः न पुरुषार्थः। स्वाध्यायाध्ययनस्य अध्ययनप्राप्यत्वप्रतीते तव्यप्रत्ययेन स्वाध्यायाध्ययन प्राप्यत्वप्रतीते स्वाध्यायोऽध्येतव्यः तत्र अक्षरावाप्तिफलकः न तु अर्थज्ञानफलकः। अत्र तव्यत ननु अक्षरावाप्तिः न पुरुषार्थः। अक्षरग्रहणं पुरुषार्थः न भवति इति शङ्का उदयति।
अतोऽध्ययनेन स्वाध्यायस्य अवाप्तिरूपसंस्कारः अवाप्तेन स्वाध्यायेन अर्थावबोध इति प्रणाड्य भवदर्थज्ञानम् अध्ययन विधिः फलत्वेन गृह्णाति इत्यभ्युपगन्तव्यम् इति चेत् अर्थज्ञानम् अध्ययन विधि फलम् इति यद् भवता स्वीक्रियते तो तत्र अक्षरग्रहणं तत्र अक्षरावाप्तिः पुरुषार्थः न भवति। न भवति अक्षरावाप्तिः पुरुषार्थः न भवति। अर्थज्ञानम् अध्ययन विधिः फलत्वेन गृह्णाति इत्यभ्युपगन्तव्यम् इति चेत् अर्थज्ञानम् अध्ययन विधेः फलत्वेन गृह्णीयात् तत्र अध्ययन विधिः अर्थज्ञानफलकः इति स्वीकुर्यात् चेत् तत्र किमर्थज्ञानं पुरुषार्थः गृह्णाति इत्यभिगन्तव्यम् इति चेत् किम् अर्थज्ञानं पुरुषार्थः इति प्रश्नः भवति। पशुपुत्रादिवत् पुरुषार्थोपयोगितया गौणपुरुषार्थं तु अक्षरावाप्तेरपि तुल्यम्। तो ये अर्थज्ञानं केषाञ्चित् मते भवति गौणपुरुषार्थत्वं। पशुपुत्रादिवत् पुरुषार्थोपयोगितया पुरुषार्थं तु अक्षरावाप्तेरपि तुल्यम्। अवश्यं च अर्थज्ञानं फलम् अभ्युपगच्छतापि क्वचित् कदाचित् अक्षरावाप्ति अपि फलत्वेन अभ्युपगन्तव्या। अक्षरज्ञानम् अर्थज्ञानं फलं कस्य स्वाध्यायस्य इति येषां मते एवं मन्यते तेषां मतेपि अर्थज्ञाने दृष्टफले न फलत्वेन अभ्युपगन्तव्या। अवश्यं च अर्थज्ञानं फलम् अभ्युपगच्छतापि क्वचित् केचित्सु स्थलेषु अक्षरावाप्तिरपि फलत्वेन अभ्युपगन्तव्या। येषां मते अर्थज्ञानं स्वाध्यायफलं तेषां मतेपि अक्षरावाप्तिः अपि फलत्वेन अभ्युपगम्यते। न खलु हुंफटादीनां स्तोभाक्षराणाम् अर्थोऽस्ति। न वा निषेधवाक्यानां ये पुरत् क्वचित् इति यत् प्रोक्तं तत्र उदाह्रियते। न खलु हुंफटादीनां स्तोभाक्षराणाम् अर्थोऽस्ति। न वा निषेधवाक्यानाम् अर्थवत्वेपि तदध्ययनस्य अर्थज्ञानं फलम् अभ्युपगन्तुं शक्यम्। निषेधवाक्यानाम् अर्थवत्वेपि तदध्ययनस्य अर्थज्ञानं फलम् अभ्युपगन्तुं न शक्यते। तत्र अर्थज्ञानदृष्टफले नियमविधे अवकाश निषेधवाक्यानाम् अर्थवत्वेपि निषेधवाक्यानि सन्ति किं न कलञ्जं भक्षेत्। न वा निषेधवाक्यानाम् अर्थवत्वेपि तदध्ययनस्य अर्थज्ञानं फलम् अभ्युपगन्तुं शक्यम्। तत्र अर्थज्ञाने दृष्टफले नियमविधेरवकाशाभावात्। अर्थज्ञाने अर्थज्ञानं दृष्टफलम् अर्थज्ञानं स्वाध्यायस्य दृष्टफलं तत्र नियमविधेरवकाशः नास्ति। नियमजन्यविधिवार्क अर्थज्ञानवताम् एव विहितानुष्ठानम् अभ्युदयकरम् इति वत् अध्ययनजन्य निषेधवाक्यार्थ ज्ञानवतामेव निषिद्धानुष्ठानं प्रत्यावायकरम् इति नियमफलमाश्रियते। तदा तदध्ययनरहितानां तत्शाखिनां हिंसानिर्दादिभिः प्रत्यवायो न स्यात्। ये स्पष्टं भवति। निषिद्ध अनुष्ठानम् अध्ययनजन्य विधिवाक्यार्थ ज्ञानवतां विहितानुष्ठानम् अभ्युदयकरम् इति वत् अध्ययनजन्य निषेधवाक्यार्थ ज्ञानवतामेव केवलम् अध्ययनजन्य विधि वाक्यार्थ ज्ञानवतामेव अन्ये सन्ति अध्ययनजन्य निषेधवाक्यार्थ ज्ञानवतामेव निषिद्धानुष्ठानं प्रत्यवायकरम् इति नियमफलम् आश्रियते। यथा नोद्यन्तमादित्यमीक्षेत भवतां संध्यासु वर्तते।
न अस्तमितम् अस्तं किं वाक्यं किं वर्तते? नोद्यन्तमादित्यमीक्षेत निषेधवाक्यं। तत् उद्यन्तम् उद्यन् आदित्यम् आदित्यस्य दर्शनं प्रत्यवायः भवति, प्रत्यवायाय भवति। निषेधवाक्यानाम् अर्थवत्वेपि तदध्ययनस्य अर्थज्ञानं फलम् अभ्युपगन्तुं न शक्यं। तदर्थज्ञाने दृष्टफले नियमविधेर अवकाशात्। अर्थज्ञानं दृष्टफलम् इति कश्चित् नियमः तत्र नास्ति, तस्य ईदृशः कश्चित् नियमः तत्र कल्पयितुं न शक्यते। यदि तावद् अध्ययनजन्यविधिवाक्यार्थज्ञानवताम् एव विहितानुष्ठानम् अभ्युदयकरम् इतिवत् अध्ययनजन्यनिषेधवाक्यज्ञानार्थवताम् एव निषिद्धानुष्ठानं प्रत्यवायकरम् इति नियमफलम् आश्रियते, तदाध्ययनरहितानां तत्शाखिनां हिंसानृतादिभिरपि प्रत्यवायो न स्यात्। यदि प्रत्यवायः श्रूयेताम्, प्रत्यवायः श्रोत्रियाणाम् अधीतवेदानां प्रत्यवायः कथं भवति? तो अधीयतां यदि एवं स्यात् तर्हि निषिद्ध अनुष्ठानादिभिः प्रत्यवायकरं यद् नियमफलम् आश्रियते अध्ययनरहितानां तत्शाखिनां यैः अध्ययनरहितं येषां स्वाध्यायः नास्ति, ये वेदाः दुर्ब्राह्मणप्रकृतिकानाम् अध्ययनरहिताः तस्मिन् शाखायां येषां वेदाः विच्छिन्नं परम्परा, तेषां तत्शाखिनां हिंसानृतादिभिः प्रत्यवायो न स्यात्। यदि निषिद्धवाक्यानां स्वाध्यायो ध्येतव्यः इति पुरस्कृत्य निषेधवाक्यानां अनुष्ठानं प्रत्यवायकरम् इति नियमफलम् आश्रियते, तो तर्हि यदि निषिद्ध अनुष्ठानेन प्रत्यवायः भवति इति अस्य हेतुः अर्थज्ञानं स्वाध्याय अर्थज्ञानफलं स्वाध्यायः, तर्हि ये स्वाध्यायविहीनाः अध्ययनरहिताः तेषां हिंसानृतादिप्रत्यवायः न स्यात्। न स्यात् सर्वभूतानि अनृतं किम् अनृतपर अपि वर्तते कश्चित् वाक्यं। तो एषु अनधीयतां वेदाध्ययनरहितानामपि तत्प्रत्यवायः न स्यात्, किन्तु भवति एव प्रत्यवायः। वेदाध्ययने सति एतानि निषिद्धानि प्रत्यवायकरणानि विशिष्य ज्ञानावश्यं भावात् तदनुष्ठाने प्रत्यवायो भवेत्। अत्र बुद्धिपूर्वकं कृते सति अधिकम् एव प्रत्यवायः भवति। लोकव्यवहारेपि यदा कश्चित् लोकव्यवहारेपि निषिद्धाचरणेन यदि बुद्धिपूर्वकं क्रियते, ज्ञाते सति अपि क्रियते, तस्य अधिकं प्रत्यवायः भवति। अज्ञात्वा स्वल्पं भवति। त्रिविधा भवति ये निषिद्धानां कृतकारित अनुमोदित कायिक वाचिक मानसिक रहसि प्रच्छन्न प्रकट अपरा भवति कृतकार एतेषां निषिद्धानुष्ठानानि कृतकारित अनुमोदित ज्ञात अज्ञात ज्ञातानां प्रायश्चित्तम् अज्ञातानां ज्ञातानां नाम बुद्धिपूर्वकं ज्ञाते सति अपि ये वेदादिषु अध्ययनकाले ज्ञाते सति अपि ये तत्र निषिद्धं येषाम् आचरणं भवति तेषाम् अधिकं प्रत्यवायः। ये लोकाचारे तु एवमेव प्राप्यते। ये न जानन्ति वराकाः, यैः वेदाध्ययनम् एव न कृतं स्वाध्यायविहितानां, तो अत्र तत्शाखिनां नाम तस्मिन्नेव शाखायां ये दीक्षिताः दुर्ब्राह्मणादयः तेषां भवति प्रत्यवायः। तत् प्रत्यवायफलकं निषिद्धानुष्ठानं न शास्त्रार्थः। अथ उच्यते
निषेधवाक्येषु प्रत्यवायफलकं निषिद्धानुष्ठानं न शास्त्रार्थः। नारायण किन्तु प्रत्यवायपरिहारफलकं तदनुष्ठानम् इति तद्विषयो नियमः। तत्र नियमः नियमेन निषेधवाक्येषु प्रत्यवायफलकं निषिद्धानुष्ठानम् अत्र शास्त्रतात्पर्यं शास्त्रार्थः नास्ति। किन्तु प्रत्यवायपरिहारफलकं तदनुष्ठानम् अनुष्ठानं निषेधवाक्येषु अविहितस्य अकरणम् इति प्रत्यवायः अविहितस्य अकरणम् एव तत् अनुष्ठानं भवति तद्विषयो नियमः। अध्ययनपूर्वकनिषेधवाक्यार्थज्ञानवत एव निषिद्ध अननुष्ठानं प्रत्यवायपरिहाराय भवति। तो अध्ययनपूर्वकं ये निषिद्धवाक्यार्थज्ञानं येषां निषेधवाक्यार्थं ज्ञानं भवति यथा नोद्यन्तमादितम् आदित्यमीक्षेत तत् अध्ययनपूर्वकं येषां निषेधवाक्यार्थज्ञानं येषां भवति तेषां निषिद्ध अननुष्ठानं प्रत्यवायपरिहाराय भवति। तेन यः प्रत्यवायः जन्यते तस्य परिहाराय निषिद्धस्य अनुष्ठानाभावः। तथा च निषिद्धानुष्ठानेन प्रत्यवायजने निषेधवाक्यार्थज्ञानं नापेक्षितम् इति। निषिद्ध अनुष्ठानेन यत् प्रत्यवायः भवति तत्र निषेधवाक्यार्थज्ञानं नापेक्षितं यतोहि तदध्ययनरहितानां तदनुष्ठाने प्रत्यवायाभावो न प्रसज्येत। तदध्ययनरहितानां येषाम् अध्ययनं नास्ति अन्नं न परिचक्षेत इत्यादिवत् निषेधवाक्यं वर्तते। तस्मात् अन्नं न परिचक्षेत न परिचक्षेत यत्र निषेधवाक्यं वर्तते तत्र अन्नस्य परिचक्षणेन प्रत्यवायः भवति। एनम् अधीत्य येन अधीतम् अन्नं न परिचक्षेत सत्तेन यदि यदि अन्नं परिचक्षेत तस्य प्रत्यवायः तत्प्रत्यवाय परिहाराय निषिद्धस्य अननुष्ठानं निषिद्धस्य अनुष्ठानाभावः। किन्तु प्रत्यवायपरिहारोपयोगी ज्ञानफलकम् अध्ययनं नानिष्टफलकम्। प्रत्यवायपरिहारोपयोगी ज्ञानफलकम् अध्ययनं नानिष्टफलकं तेषाम् अध्ययने प्रवृत्त्यभावोऽपि न प्रसज्यत। ये अध्ययनरहितानां तदनुष्ठाने प्रत्यवायाभावः न प्रसज्यते। प्रत्यवायपरिहारोपयोगी ज्ञानफलं फलकम् अध्ययनं नानिष्टफलकम् इति तेषाम् अध्ययने प्रवृत्त्यभावोऽपि न प्रसज्यत इति। एवमपि अनधीतवेदानां निषिद्ध अननुष्ठानेऽपि प्रत्यवाय परिहाराद अवश्यं भावी प्रत्यवायः। ये हि वेदाध्ययनं न कृतं येन न ज्ञातं तस्मादन्नं न परिचक्षेत इत्यादिवत् तेन अनधीतवेदानां तादृशानां निषिद्ध अननुष्ठानेऽपि अत्र यदि न कुर्यात् किं भवति किञ्चित् संविभजेत ये ब्रह्मचारी पक्षे न संविभजेत तत्र निषिद्ध ये अनधीयानाः अनधीतवेदानां तेषां निषिद्ध अननुष्ठानेऽपि तर्हि यदि निषिद्धं वेदे यत् निषिद्धं ते यद्यपि न कुर्युः तत्र प्रत्यवायपरिहारात् अवश्यं भावी प्रत्यवायः तत्तेन प्रत्यवायस्य परिहारः न भविष्यति। तदनुष्ठानेन एव अस्तु इति प्रतिसन्धानेन तेषां निषिद्धानुष्ठानप्रसङ्गो दुर्वारः। अध्ययनं विनोपायान्तरेण निषेधवाक्यार्थजननात् प्रत्यवैयात् इति नियमफलमाश्रीयत इति चेत् तत्र अध्ययनं विना उपायान्तरेण निषेधवाक्यार्थ तो तत्र लोके भी भवति। लोके भी महिलादयः ये वेदं न पठन्ति व्रात्यादयः अपि वेदेषु यद् निषिद्धं तत् यथा बृहदारण्यके तस्मात्
य एवं विद प्राणोपासकः प्राणान् न छिन्द्यात् अपि कृकलासस्य उदाहरण्यके वर्तते। तो येन अधीतं स च कृकलासस्य अपि प्राणान् न छिन्द्यात्, येन नाधीतं स च लोकरूढ्या जानाति। कृकलासः न मारितव्यः। तो अत्र ये शंका उदयति, अध्ययनं विना उपायान्तरेण लोकरूढ्या यद्वा वृद्धवाक्यं पुरस्कृत्य उपायान्तरेण निषेधवाक्यार्थ जननात् प्रत्यवयात् निषिद्धफलम् आश्रीयत इति चेत् एवं सति अध्ययनरहितानां निषिद्धवर्जनार्थम् उपायान्तरेण न तदभावे तत्कृतः प्रत्यवायः। अत्र ये उपायान्तरेण निषेधवाक्यार्थं जानन्ति न कुर्वन्ति, जननात् प्रत्यवयात् निषेधवाक्यार्थ जननात् प्रत्यवयात् इति नियमफलाश्रीयत इति चेत् अध्ययनं विना एकस्तु यद् नद्यन्तमादित्यमीक्षेत तो तस्य अध्ययन विना उपायान्तरेण ये निषेधवाक्यार्थ जननात् तेषां प्रत्यवायः भविष्यति इति नियमफलम् आश्रीयत इति चेत् एवं सति अध्ययनरहितानां निषिद्धवर्जनार्थम् उपायान्तरेण न तद्ज्ञाने तत्कृतः प्रत्यवायः तद्ज्ञाने तत्कृतः प्रत्यवायः उपायान्तरेण न तद्ज्ञाने तत्कृतः प्रत्यवायः तदज्ञाने निषिद्ध अनुष्ठानकृत इति उभयथा अपि वर्जनीयः प्रत्यवायो भवेत्। प्रत्यवायः उभयथा अपि वर्जनीयः स्यात्। स्पष्टं भवति? नहीं। ये अध्ययनं विना उपायान्तरेण निषेधवाक्यार्थ जननात् प्रत्यवयात् केषाञ्चित् स्मृतिषु तु अर्थज्ञाने अधिकारः वर्तते। शूद्रप्रभृतीनामपि स्त्रीशूद्राणामपि अर्थज्ञाने अधिकारः वर्तते। कथं? नियमफलम् आश्रीयते इति चेत् एवं सति अध्ययनरहितानां निषिद्धवर्जनार्थम् उपायान्तरेण न तद्ज्ञाने तत्कृतः प्रत्यवायः। तदज्ञाने उपायान्तरेण न तदज्ञाने अच्छा तद्ज्ञाने तत्कृतः प्रत्यवायः नास्ति। निषिद्धवर्जनार्थम् उपायान्तरेण न तद्ज्ञाने तत्कृतः प्रत्यवायः तदज्ञाने निषिद्धानुष्ठानकृत इति उभयथाप्यवर्जनीयः प्रत्यवायो भवेत् इति उभयथापि अवर्जनीयः प्रत्यवायो भवेत्। तस्य प्रत्यवाय निषिद्धानुष्ठानकृत और अपरः उपायान्तरेण यदि जानीयात् तत् तस्मादपि प्रत्यवैति। अवर्जनीयः प्रत्यवायो भवेत्। उभयथापि अवर्जनीयः प्रत्यवायः भवेत्। तत्र प्रत्यवायः उभयथापि तस्य परिहारः प्रत्यवायस्य न भवति। अनधीतवेदानाम् और अपरः उपायान्तरेण अध्ययनं विना उपायान्तरेण निषेधवाक्यार्थ जननात् प्रत्यवयात् इति नियमफलम् आश्रीयते। तो उभयथापि तस्य प्रत्यवायः अवर्जनीयः अर्थात् अनिवार्यः। एवं अध्ययन संध्यावन्दनादि विध्यर्थवादानां अध्ययनात् प्राग उपायान्तरेण ज्ञाने अध्ययन विधि अतिक्रमेण तदज्ञाने अध्ययनादिषु अप्रवृत्त्याः च प्रत्यवाय प्रसंगो दृष्टव्यः। अत्र अध्ययनात् केषाञ्चित् मते अधीयतां ब्रह्मचारिणां कृते श्रौतं संध्यावन्दनादिषु ब्रह्मचारिणाम् अधिकारः नास्ति। ये स्वामी विमलानंद तीर्थ पादानां मते स्मार्ते अधिकारः श्रौते संध्यावन्दनादिषु अधिकारः यावत् समावर्तनं तावत् न भवति। नित्य अग्निहोत्र संध्यावन्दनादौ अधिकारः न भवति।
किन्तु अत्र ये शाखाभेदेन तत्र भविष्यति, सूत्रादिषु नियमः भवति। तस्मात् एवं अध्ययनसन्ध्यावन्दनादि विधेयर्थानाम् अध्ययनात् प्रागुपायान्तरेण तत्र ये हृदञ्च सत्यञ्च विहितात् अगमर्षं सूक्तेन आचमनं क्रियते। यद्वा भवतां सन्ध्यादीनां ये कति मन्त्राः भवन्ति, हिरण्यवर्णा शुकयः इत्यादि, तो एतेषां यावत् समावर्तनम् अध्ययनम् अक्षरग्रहणम् अर्थज्ञानं यावत् भवति ततोपि पूर्वम् एव सन्ध्यादीनां ज्ञानं तु भवति एव। अक्षरग्रहणम् अर्थज्ञानं वरं न स्यात्, किन्तु अक्षरज्ञानं भवति एव। सन्ध्यावन्दनादि विधिर्थानाम् अहरः सन्ध्यामुपासीत इति किं स्मार्तम् एतत् श्रौतं वा? सतीशामाबाद अहरः सन्ध्यामुपासीत इति श्रुतिवाक्यमेव इति मन्ये। केचित् शाखीयेषु भटूनां श्रौते अधिकारः न भवति। उपकुर्वाणाः तेषां नास्ति। तत् येषां पूर्वपक्षः वर्तते सन्ध्यावन्दनादि विध्यर्थानाम् अध्ययनात् प्राग् उपायान्तरेण ज्ञाने, उपायान्तरेण स्वाध्याय विधि व्यतिरिक्तेन उपायेन ज्ञाने अध्ययनं विध्यति क्रमेण तदज्ञाने अध्ययनादिषु प्रवृत्त्या च प्रत्यवाय प्रसंगो द्रष्टव्यः। तो यदि अनधिहित वेदानां निषिद्धा अननुष्ठानेऽपि प्रत्यवाय परिहारात् अवश्यं भावी प्रत्यवायः। एवं प्रत्यवायोः अवर्जनीयः उभयथा अपि अवर्जनीयः प्रत्यवायः भवेत्। तो अत्र सन्ध्यावन्दनादिषु इति चेत् भटूनाम् अध्ययनात् पूर्वम् अधीयतां वा सन्ध्यावन्दनादि मन्त्राणां यत् तत्र उपायान्तरेण अधिगताः मन्त्राः इत्येव मन्तव्यः। सन्ध्यादिषु उपयोगीनां मन्त्राणाम् उपायान्तरेणैव अध्ययनं भवति। तो तेन तत्रापि प्रत्यवायप्रसङ्गः स्यात्, प्रत्यवायप्रसङ्गो द्रष्टव्यः। तस्मात् स्तोभाक्षरेषु अध्ययनात् प्राग् अपि अवश्यावगन्तव्यार्थेषु विधिनिषेधवाक्येषु च अक्षरावाप्तिरेवाध्ययनफलम् इति अवश्य अभ्युपगन्तव्यत्वात् अवैरूप्याय सर्वत्रापि सैव फलम् इत्यभ्युपगन्तुं युक्तम्। तो तत्र निषेध यत् उभयथा यत् प्रत्यवायः भवति तत् प्रत्यवायः अक्षरग्रहणे न भवति। अक्षरावाप्तिरेव अध्ययनफलम्। विधिवाक्येषु निषेधवाक्येषु अपि अक्षरावाप्तिरेव अध्ययनफलम्। तर्हि एव यावत् अर्थज्ञानं न भवति तावत् एवम् आचमनादौ केवलं मन्त्रपाठमात्रम् एव क्रियते भटुभ्यः। यदना पावकर्षं मनसा वाचा हस्ताभ्यां पदव्यामनिशिष्ण अहस्तदवलुम्पतु यत्किञ्च दुरितं वै इदमामृतमापो सूर्ये ज्योतिर्जुहोमि स्वाहा। तो अर्थज्ञानं न भवति, केवलं शब्दज्ञानमात्रं भवति। तेन एतेषां मते तेन प्रत्यवायः न भवति। अन्यथा अच्छा सति एवं सति एव अध्ययनं प्रति स्वाध्यायस्य प्राधान्य समर्पकः तव्य प्रत्ययो अर्थवान् भवति। यदि तव्यत्र तव्य प्रत्ययः स्वाध्यायो ध्येतव्यः अस्मिन् तव्य प्रत्ययः तर्हि एव अर्थवान् भवति। अन्यथा स्वाध्यायाध्ययनेन अर्थज्ञानं भावयेत् इति विपरिणामे स्वाध्यायस्य उपादेयाध्ययनगुणत्वेन प्राधान्यभङ्गात् तव्यप्रत्ययः कर्मत्वाभिधायी अनर्थकः स्यात्। अध्यायोध्येतव्यः ननु तथापि अर्थज्ञानमपि संभवस्थलेषु अध्ययनविधिफलत्वेन अवश्यम् अभ्युपगन्तव्यम्। अन्यथा वेदवाक्यानां तत्र तत्रार्थे तात्पर्यासिद्ध्या
तन्निर्वाहार्थ लक्षणादि कल्पनायाः उच्छेद प्रसंगात्। वेदवाक्यानाम् अर्थे तात्पर्य असिद्ध अर्थेन तस्य वेदवाक्यानां तात्पर्य अर्थः न भविष्यति। वो तात्पर्ये अर्थज्ञान संभव स्थलेषु अध्ययन विधि फलत्वेन अवश्यम अभ्युपगन्तव्यम्, अर्थज्ञानमपि अभ्युपगन्तव्यम्। अन्यथा वेदवाक्यानां तत्र तत्रार्थे तात्पर्यासिद्ध्या तन्निर्वाहार्थ लक्षणादि कल्पनोच्छेद प्रसंगात्। अर्थावबोधमुद्दिश्य उच्चारणेन ही लोके वाक्यानां तात्पर्यम् अवगम्य तन्निर्वाहार्थं मुख्यार्थः संभवे लक्षणादिकं कल्प्यते, न तु उच्चारणमात्रेण। अर्थबोधम् उद्दिश्य शब्दोच्चारणे ही लोके वाक्यानां तात्पर्यम् अधिगम्य तन्निर्वाहार्थं मुख्यार्थ संभवे लक्षणादिकं कल्प्यते, न तु उच्चारणमात्रेण। अतएव गौरश्वः पुरुषो हस्ति इत्युच्चारणमात्रेण अश्वादिपदानां गविलक्षणा च न कल्प्यते। यदा विशिष्टार्थबोधमुद्दिश्य तेषाम् उच्चारणम् इति तात्पर्यम् अवगम्यते तदैव निर्वाहार्थम् अयं गौः पुंगवः अश्वो वेगवान् पुरुषो नियतचेष्टः हस्ती महाबल इत्येषां तत्र लक्षणा कल्प्यते। शोभनम्। सिंहो माणवकः अग्निर्माणवकः इत्यादिवत् एवं च वेदवाक्यानाम् अर्थावबोधमुद्दिश्य उच्चारणाभावे तात्पर्यासिद्ध्या तन्निर्वाहार्थ लक्षणा गौण्य अनुवृत्ति अनुषंग अध्याहार व्यवधारण कल्पनोच्छेद प्रसंगात् एतेषाम् उच्छेदः भविष्यति। लक्षणायाः गौणी अनुवृत्ति अनुषंग अध्याहार व्यवधारण कल्पनोच्छेद यत् पुरा जैमिनि प्रवृत्तीनां सूत्रकालुष्यं यदाशंकितं तत् एभ्यः कारणेभ्यः वर्तते। येषां कल्पनाया उच्छेद प्रसंगात् अवश्यं वेदे अपि अर्थावबोधम् उद्दिश्य उच्चारणं कर्तव्यम्। अन्यथा उच्चारणस्य तत् ये किं पाठः आर्षपाठः सर्वेभ्यः न स्वीक्रियते एव। आर्षपाठः वर्तते किन्तु अर्थज्ञानं विना उत्तमे पक्षे वेदे अर्थावबोधम् उद्दिश्य उच्चारणं वक्तव्यम्। वेदे तु लोक इव तमुद्दिश्य रागप्रयुक्तम् उच्चारणं न संभवति, विधिप्रयुक्तम् एव तदा श्रेणीयम्। रोगे रागप्रयुक्तम् उच्चारणं तद्भवति केषाञ्चित् मन्त्राणां यरवाणा तरवाणा इत्यादि तत्र वेदे व्याकरणे वा रागप्रयुक्तम् उच्चारणं तत्र लोकवत् तद्वद् वेदे न संभवति, विधिप्रयुक्तम् एव तदा श्रेयणीयम्। उच्चारणमपि तत्र भवति शाखाभेदेन एकारस्य येकार उच्चारणम्, एकारस्य ये इति उच्चारणं भवति, तत् सर्वम् उच्चारणम् अपि विधिप्रयुक्तं, तस्य अर्थः अपि अर्थावबोधः अपि विधिप्रयुक्तं। विधिश्च अध्ययनविधेरन्यो न दृश्यत। विधिः अध्ययनमन्तरेण यदा अस्माकम् आचार्यैः अपि वर्तते सतीशां महाभाग स्वाध्यायानन्तर्यं तु सामान्यं। स्वाध्यायानन्तर्यं न तु धर्मज्ञानस्य समादिषु सत्सु एषु सत्सु धर्मज्ञानात् पूर्वं पश्चाच्च ब्रह्म जिज्ञासितुं शक्यः। एवं स्वाध्यायानन्तर्यं तु सामान्यम्।
सिद्ध्यर्थो न तु स्वाध्यायाध्ययनजन्यार्थज्ञानवत् तत्तद्वाक्योक्तफलं भवति। अस्य स्वाध्यायानं विधिश्च अध्ययनविधेरन्यो न दृश्यते इति तेनैव अर्थावबोधमुद्दिश्य गुरुमुखोच्चारण अनुच्चारण रूपम् अध्ययनं विधीयत इति कामेनापि स्वीकर्तव्यमाण। एवं च दृष्टफलेपि अर्थावबोधे विधिरन्यतो सिद्ध्यः अन्यतो असिद्ध्य तत्तात्पर्यस्य सिद्ध्यर्थो न तु स्वाध्यायाध्ययनजन्यार्थज्ञानवत एव तत्तद्वाक्योक्तं फलं भवति इति नियमार्थो नाप्योपायान्तरेण अर्थज्ञाने प्रत्यवायप्रदर्शनार्थ निषेधवाक्यादिषु न प्रागुक्तो दोषः। अब ये मन्ये पूर्व पक्षात्र वर्तते। विधीयता इति न दृश्यते न दृश्यता इति विधीश न दृश्यते इति अध्ययनविधेरन्यो विधि न दृश्यते इति तेनैव अर्थावबोधमुद्दिश्य गुरुमुख उच्चारण अनुच्चारण रूप अनुच्चारणं मन्ये प्रत्युच्चारणं भविष्यति। रूपम् अध्ययनं विधीयत इति अकामेन अपि स्वीकर्तव्यम्। अकामेन ये तत्र अकामेनापि स्वीकर्तव्यं नाम ये तत्र यः स्वाध्यायादि फलं न इच्छति तेनापि स्वीकर्तव्यम्। एवं च दृष्टफले अपि अर्थावबोधे विधिरन्यतो सिद्ध्यतः तात्पर्यस्य अन्यतो असिद्ध्यतः तात्पर्यस्य सिद्धार्थो न तु स्वाध्यायाध्ययनजन्य अर्थज्ञानवत् विधि अर्थावबोधे विधिः अन्यतो असिद्ध्यतः तात्पर्यस्य सिद्ध्यर्थे न तु स्वाध्यायजन्य अर्थज्ञानवत एव तत्तद्वाक्योक्तं फलं भवति इति नियमार्थो नाप्युपायान्तरेण अर्थज्ञाने प्रत्यवाय दर्शनार्थ इति निषेधवाक्यादिषु न प्रागुक्तो दोषः। ये प्रत्यवाय ये प्रोक्तं यथापि अवर्जनीयः प्रत्यवायो भवेत् इति तत्र निषेधवाक्यादिषु प्रागुक्तः दोषः नास्ति। स्तोभाक्षरेषु परमर्थशून्येषु अर्थावबोधफलासंभवात् अक्षरावाप्तिमात्रं फलम्। स्तोभाक्षराणि गेयं भवति, गेयं स्तोभाक्षराणि हुंफट् इत्यादि। हुंफट् परमर्थशून्येषु यत्र येषाम् अर्थः न भवति, अर्थशून्येषु फलत्वं तत्र न भवति, तत्र केवलम् अक्षरावाप्तिमात्रं फलम्। न च एवं विधिवैरूप्य दोषः। विधिवैरूप्य नाम कश्चित् दोषः अत्र न प्रसज्यते। यदेव किंचन विध्यन्तरोपयोगी स्वाध्याय संस्कार रूपेण अध्ययनेन शक्यं भावयितुं तत् सर्वम् अनेन भावयेदिति एकैव वचनभङ्ग्या उभयार्थत्वलाभात्। स्वाध्याय संस्कार रूपेण अध्ययनेन शक्यं यत् भावयितुं शक्यः तत् सर्वम् अनेन भावयेदिति एकवचनभङ्ग्या उभयार्थत्वलाभः। विध्यन्तर उपयोगी स्वाध्याय संस्कार रूपेण यत् यदि भवति किम् अक्षराव्याप्तिः अर्थावगतिर्वा तत्र विध्यन्तर उपयोगी स्वाध्याय संस्कार रूपेण अध्ययनेन शक्यं भावयितुं विध्यन्तरोपि अन्यान्यपि शक्या अन्यान्यपि ऋगादीन् यथाशक्तिम् अर्थतः यथाशक्तिम् अभ्यस्य। अत्र छान्दोग्योपनिषद् इत्यस्य अन्तिमे भागे तस्य भाष्ये भगवता भाष्यकारेण लिखितं। स्वाध्यायः अत्र समावर्तनानन्तरं स्वाध्यायादिभिः कालं नयेत्। तदनन्तरं स्ववेद शाखामधीत्य शक्या अन्यान्यपि ऋगादीन् अभ्यसेत्।
तो तद मन्ये तद भवति विध्यन्तरोपयोगी स्वाध्याय संस्कार रूपेण अध्ययनेन शक्यं भावयितुं तत्सर्वम् अनेन भावयेदिति एकवचन भंग्या उभयार्थ लाभः अर्थात विधि वैरूप्य दोषः अत्र न प्रसज्यते। एवं च क्रमफलम् अपि संगृहीतं भवति। ये क्रमनियमः अपि अनेन समर्थ्यते। क्रमविशेष विशिष्ट वर्णपदवाक्य संघातो हि स्वाध्याय शब्दार्थः। अत्र क्रमः भिन्ने अर्थे स्वीकृतम्। क्रमविशेष विशिष्ट वर्णपदवाक्य संघातो हि स्वाध्याय शब्दार्थः। स्वाध्यायः भवति क्रमविशेष विशिष्ट वर्णपदवाक्य संघातः। अतोऽध्ययन विधिः क्रमविशेष विशिष्टतयैव स्वाध्यायस्य अध्ययनं विधत्ते। अध्ययन विधिना किं विधीयते? क्रमविशेष विशिष्टतया एव स्वाध्यायस्य अध्ययनं विधीयते। क्रमविशेषस्य चैतत् प्रयोजनं यत् समिदादिविधिवाक्य पाठक्रमेण प्रयाजादि अनुष्ठानोपयोगी आग्नेया अग्निशोमीयादि मंत्रपाठक्रमेण यदनुष्ठानोपयोगी च स्मृतिक्रमः काम्येष्टिकाण्ड समाम्नातानाम् ऐन्द्रियाग्नीनां याज्ञानुवाक्य अकाण्ड समाम्नातानां याज्ञानुवाक्याकाण्ड वाक्याकाण्ड समाम्नातानाम् उभाव इंद्राग्नि उभावामिन्द्राग्नि आहुवध्या इत्यादि मंत्राणां यथासंख्यं पाठक्रमेण अंगांगी भावः अस्य स्वाध्यायः इति नाम। स्वाध्याय विधिना अत्र किम् अध्ययन विधिः एवं भवति। क्रमविशेष विशिष्टतया एव स्वाध्यायस्य अध्ययनं क्रमविशेष विशिष्टतया स्वाध्यायस्य तो इत्यादि क्रमेण इत्यादि मंत्राणां यथासंख्यं पाठक्रमेण अंगांगी भावः। उच्चैष्ट्वादि स्वर विधिषु उच्चैष्ट्वा उच्चैस्तरां वा वषट्कारः नहि उच्चैस्तरां वा वषट्कारः। उच्चैष्ट्वादि स्वर विधिषु वेदोपक्रमणे ऋगादिपदानां ऋग्वेदादिषु लक्षणा इत्यादि। यत्र तु नैतादृशं फलमस्ति उच्चैष्ट्वा इति किं भवति गन्तुं शक्यते? सतीशा जी गता किम्? उच्चैष्ट्वादि स्वरविधिषु उच्चैस्वराः भवन्ति। उच्चैर् ऋग्वेदः नीचैः सामवेद उपांशु यजुषा इति ऋङ्मन्त्राणाम् उच्चैः, साममन्त्राणां यजुष तत्र नीचैः, एवं यजुर्मन्त्राणाम् उपांशतया इति धर्मः उक्तः वर्तते। स्वरविधिषु वेदोपक्रमणे ऋगादिपदानां ऋग्वेदादिषु लक्षणा उच्चैः एवं तत्र ऋचा इति शब्दस्य यत्किञ्चित् ऋङ्मन्त्रः इति नास्ति, ऋग्वेदपरकतया तत्र लक्षणा कृता। यत्र तु नैतादृशं फलमस्ति तत्र क्रमस्य जपयज्ञादि होम यज्ञादिमात्रोपयोगः। उच्चैष्ट्वादि मन्ये उच्चैरुदात्तः नीचैरनुदात्तः समाहारः स्वरितः इति अर्थस्तु नास्ति। न स्वामिचरण, अयं मीमांसायाः एव विषयः। अच्छा। अत्र ऋक्परतया वा ऋग्वेदपरतया वा इति विचारः। तत्र विचार्य वेदपरकत्वं निर्णीतमस्ति। एवं फलं यत्र एतादृशं फलं नास्ति तत्र क्रमस्य जपयज्ञादिमात्रोपयोगः। न च एवं अध्ययनस्य अर्थज्ञानादिफलान्वये तव्यप्रयोग प्रत्ययोक्त स्वाध्याय प्राधान्यभंगो दोषः। यदि स्वाध्यायो धेतव्यः इत्यस्मिन् एवं ये क्रियते किं भवति तत्र विधिवैरूप्यदोषः न आयाति।
अध्ययनफलस्य एवं विधो अर्थः क्रियते न च एवं अध्ययनस्य अर्थज्ञानादिफलान्वये तव्यप्रत्ययुक्त स्वाध्याय प्राधान्यभंगः दोषः न भवति। प्राधान्यभंगदोषः आदौ विधिवैरूप्यदोषः निवारितः, इदानीं प्राधान्यभंगदोषः स्वाध्याय प्राधान्यभंगदोषः निवारितः। स्वाध्यायस्य उपादेय अध्ययनगुणत्वेपि तस्यार्थ सिद्धम् अध्ययन संस्कार्यत्वम् अप्यस्ति। अध्ययनस्य तत्संस्कृत स्वाध्यायं द्वारम् अनपेक्ष्य तदर्थज्ञानादि निष्पादकत्वा संभवात्। अध्ययन संस्कृत स्वाध्याय द्वारा तदर्थज्ञानादि निष्पादकत्वं न संभवति। तव्य प्रत्ययेन चरुमुपदधाति इत्यत्र द्वितीयया चरुरूपो उपधान चरोरुपधान संस्कार्यत्वस्यैव तस्यानुवाद इत्युपपत्तेः अग्निप्रकरणाम्नातेन चरुम् उपदधाति इति विधिना चरूपधाने स्थलांगतया विनियुज्यमाने तस्य साक्षात् स्थलनिर्वर्तकत्वायोगात् उपहितेन चरुणा तन्निवृत्तिदर्शनात् च उपधानस्य स्थलांगत्वं चरुसंस्कारद्वारकम् इति अर्थसिद्धमेव हि चरोर् उपधानसंस्कार्यत्वं द्वितीयया अनुद्यते। एवं इहाप्यध्ययनस्य तत्समाप्त्य अनन्तरारम्भणीय मीमांसा परिचयोत्तरकाल भाविनी अर्थज्ञाने साक्षात् कारणत्वायोगाद् अध्ययन गृहीत स्वाध्यायेन कालांतरे स्मृति समारूढ़ेन द्वारेण अर्थज्ञान दर्शनात् च अर्थसिद्धं स्वाध्यायस्य अध्ययन संस्कार्यत्वं तव्य प्रत्ययेन अनूद्यत इति उपपद्यते। यदि अधीतेन स्वाध्यायेन अर्थज्ञानं भावयेदिति विधिपरिणाम इष्यते तदा स्वाध्यायस्य उपादेयत्वे अपि अध्ययनस्य तद्विशेषणत्वात् अध्ययनं प्रति स्वाध्यायस्य न प्राधान्य प्रतीति भंगाशंकावकाशः। प्राधान्य प्रतीति प्राधान्य भंगशंका प्राधान्य भंग इति पुरा निवारितं दोषः। प्राधान्य भंग दोषः पुरा निवारितः। पुनः तस्य स्थूनानि खनन न्यायेन पुनः निरस्यते। प्राधान्य भंग दोषः पुनः निवार्यते। साक्षात्करण अस्य मीमा आदौ अध्ययनस्य अध्ययन समाप्त्यनन्तरम् आरंभणीय मीमांसा परिचय उत्तरकाल आदौ अध्ययन समाप्तिः समावर्तितः तदनन्तरं भवति मीमांसा परिचयः। तदनन्तरं उत्तरकाल भाविनी अर्थे अर्थज्ञाने मन्ये आरंभणीय समाप्त्यनन्तरं तु केवलं मीमांसाया आरम्भमात्रं भवति। तदनन्तरं भवति अर्थज्ञानम्। अर्थज्ञाने साक्षात् कारणत्वात् योगात् कारणत्वायोगात् साक्षात् कारणत्वे अर्थज्ञानस्य तत् अध्ययनगृहीत स्वाध्यायेन तत्र कालान्तरे स्मृति समारूढ़ेन इदानीं पूजित विचारः मीमांसा परिचयः मीमांसा क्रियते अर्थात् विचारे प्रवृत्तिर्भवति। तदानीं कालान्तरे स्मृति समारूढ़ेन द्वारेण अर्थज्ञान दर्शनात् च अर्थसिद्धं स्वाध्यायस्य अध्ययन संस्कार्यत्वं तव्य प्रत्ययेन अनुद्यत इति उपपद्यते। यदि अधीतेन स्वाध्यायेन अर्थज्ञानं भावयेदिति विधिपरिणाम इष्यते तदा स्वाध्यायस्य उपादेयत्वे अपि अध्ययनस्य तद्विशेषणत्वात् अध्ययनं प्रति स्वाध्यायस्य न प्राधान्य प्रतीतिभंग शंका अवकाशः। यदि स्वाध्यायः अधीयेत तत्र अधीतेन स्वाध्यायेन अर्थज्ञानं भावेदिति विधिपरिणामः स्वीक्रियते तदानीं स्वाध्यायस्य उपादेयत्वे अपि
अध्ययनस्य तद्विशेषणत्वात् अध्ययनं प्रति स्वाध्यायस्य न अध्ययनं प्रति स्वाध्यायस्य न प्राधान्यप्रतीति भंग शंकः। यद् मुख्यं भवति प्रधानं भवति तस्य प्रतीतिः यत् यदि न भवति साध्ये तत् दोषः समायाति, तस्य अवकाशः अत्र द्वितीयवारं निरसितम्। एवं स्वाध्यायस्य उपादेयत्वे सति एव स्वाध्यायोऽधीतव्य इति स्वशाखामात्राध्ययनविधिरिति सिद्धान्तमर्यादा संगच्छति। स्वशाखामात्राध्ययनविधि इति सिद्धान्तमर्यादा संगच्छति। अध्यायशब्दोक्तायां शाखायाम् एकवचनस्य उक्तस्य एकत्वस्य स्वशब्दोक्तस्य स्वाध्याय अस्मिन् अध्यायात् पूर्वं यः स्वशब्द वर्तते पितृपितामहादि परंपरागतत्व रूपस्य आत्मीयत्वस्य च वा विवक्षितुं शक्यत्वात्। स्वाध्याय इति पदे यत् स्व कस्य इति वीप्सायां स्वाध्याय इति पदे स्वः इति पदेन किम् अभिप्रेतम् इति शंका स्यात् चेत् पितृपितामहादि परंपरागत त्रिपुरुष परंपरातः पितृपरंपरातः पितामह परंपरातः प्रपितामह परंपरातः यः वेदः आयाति तस्य स्वाध्यायः तस्य स्व इति पदेन निर्देशः भवति। तस्मात् वा विवक्षितुं शक्यत्वात् स्वाध्यायस्य उद्देश्यत्वे तु तद्विशेषणविवक्षायाः असम्भवात् सा न संगच्छति। स्वाध्यायस्य उद्देश्यत्वे तु तद्विशेषणविवक्षायाः असम्भवात् सा न संगच्छति। स्वाध्यायस्य उद्देश्यत्वे यत् स्व शब्दोक्तेन तत् न संगच्छति। तस्मात् तात्पर्यसिद्ध्यर्थम् अर्थज्ञानम् अपि सम्भवस्थलेषु अध्ययनविधिफलत्वेन अभ्युपगन्तव्यम् इति चेत् तस्मात् तात्पर्यसिद्ध्यर्थम् अर्थज्ञानम् अपि सम्भवस्थलेषु अध्ययनविधिफलत्वेन अभ्युपगन्तव्यम् इति चेत् मैवं लोकव्युत्पत्तिसिद्धस्य शब्दानाम् अर्थपरत्वस्य औत्सर्गिकस्य क्वचित् लौकिकवाक्ये वक्तृदोषाद् अपवादे अपि अपौरुषेये वेदे तदभावात् निरपवादस्य स्वतः एव सतः तस्यार्थज्ञानोद्देश्यक शब्दोच्चारणविधि निरपेक्षतया तत्सिद्ध्यर्थं तव्यप्रयोग प्रत्ययोपात्तत्वेन श्रुतम् अक्षरावाप्तिः फलम् उल्लङ्घ्य तत् फलभूतस्य अर्थज्ञानस्यापि वैधफलत्वकल्पना योगात्। यत् ननु शब्दानाम् अर्थपरत्वमात्रं व्युत्पत्तिसिद्धं न तु अग्निहोत्रादिवाक्यं तदर्थविषयपरत्वम् इति तत्तु तत्तदर्थविशेष बोधम् उद्दिश्य उच्चारणम् अपेक्षते इति तदर्थम् अर्थज्ञानस्य वैधाध्ययनफलत्वं कल्पनीयम् इति चेत् न अध्ययनविधिनापि तदलाभात्। अत्र अस्य स्वतः एव तद अर्थज्ञानोद्देश्य शब्दोच्चारणविधि निरपेक्षतया तत्सिद्ध्यर्थं तव्यप्रत्ययोपात्तत्वेन श्रुतम् अक्षरावाप्तिफलम् उल्लङ्घ्य। यत् श्रुतमक्षरावाप्तिफलम् अक्षरग्रहणं यदि अस्मिन् तव्य इति अनेन यदि विधीयते तो श्रुतवाप्तिफलम् उल्लङ्घ्य तत्फलभूतस्य अक्षरावाप्तिफलस्य फलं भवति अर्थज्ञानम्। अध्ययनस्य फलम् अर्थज्ञानं न भवति। तत्र पुरास्य मीमांसा जाता। तस्य रसिकत्वं यत् छात्रस्य केवलम् अक्षरग्रहणपूर्वकम् एव अर्थज्ञानं भवति। अतः तत्फलभूतस्य अर्थज्ञानस्य वैधफलकत्वकल्पना योगात्।
अर्थज्ञान तत्फलस्य यत् विहितं वैधफलं विहितस्य फलं स्वाध्याय विधेः अर्थफलत्व कल्पना अर्थज्ञानस्य स्वाध्यायो ध्येतव्य इति स्वाध्याय विधेः फलत्वकल्पना तत्र न संभवति अर्थज्ञाने अक्षरावाप्तिरेव तावत् फलं भवति ननु शब्दानाम् अर्थपरत्वमात्रं व्युत्पत्तिसिद्धम् न तु अग्निहोत्रादीनां वाक्यानां तत्तदर्थविशेषपरम् इति। इदानीं शब्दानाम् अर्थपरत्वं व्युत्पत्तिसिद्धं शब्दः वैयाकरणेषु शब्दानां परिभाषा भवति अर्थवत्वम् अर्थवद धातुरप्रत्ययः प्रातिपदिकं तस्य अर्थवत् एव शब्दः भवति शब्दानाम् अर्थपरत्वमात्रं व्युत्पत्तिसिद्धम् अर्थग्रहणसमकालिकं शब्दग्रहणसमकालिकम् अर्थग्रहणं भविष्यति ये वादिना प्रत्याक्षेप्यते यद् भवता प्रोक्तं स्वाध्यायविधेः अर्थ अक्षरग्रहणं फलम् अक्षरग्रहणस्य फलं भवति अर्थज्ञानं तत् अनेन न स्वीकृतम् अस्य श्वः इतः अस्मात् अग्रे श्वः प्रवर्तयिष्यामः। ओम विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतं पश्यन् आत्मनिर्भूतं यथा निद्रया यस्साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नमः। अस्य मंत्रमपि ऊहनीयं सतीशामहाभागः जी स्वामिनाथ। श्रीकण्ठभाष्ये ओम नमो अहम पदार्थाय लोकानां सिद्धि हेतवे सच्चिदानंद रूपाय शिवाय परमात्मने जी नारायण नमो दिवाकर जी नमस्कार। हाँ नमस्कार आपको सर। और ठीक हैं आप? जी सर।